ओम हिरण्यवर्णामृणीं सुवर्णरजतस्यां चन्द्रां हिरण्यलक्ष्मीं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्त्वं कुरुतामः अश्वपूर्वां प्रतपस्यामस्ति नादप्रबोधिनीं श्रियं देवीं मोहरे श्रीर्मा देवी सुतरां कांसोस्मितां हिरण्यप्राकारां मात्रां जलधिं कुटरां सर्वयते परिमेत्यां पद्मवर्णां तामिहोपवरे श्रियां सदा जलधिं श्रियं लोके देवयुक्ताविदारां तां पद्मिनीं शरणमहं प्रपद्ये अलक्ष्मीमेव सदा सात्पुणे आदित्यवर्णे तपसो हि जातो वनस्पति समरुक्षोतमिवः तदजपनानि तपसामिलन्तो उपैतुमां देवसखा कीर्तिश्रवणिनाथः साधुभूतोऽसुराश्रेष्ठीं कीर्तिमृतिं ददातु मे सुप्तिपासामरां तेषां फलक्ष्मीं नाशयाम्यहम् भूभूतिं समृद्धिं च सर्वाभिर्णोदये भवान् गन्धद्वारां दुरादर्शां नित्यपुत्रां करेशने ईश्वरीं सर्वभूतानां तामिहोपवये श्रियं मनसः काममाकोटिं वाचा सत्यमणिमये वसूनां रूपमन्नस्य मयैः श्रेणां यतः कर्तमेन प्रजाभूता मयि सम्भवकर्तम श्रियं वासय मे कुले मातरं वर्णमालिनीम् आपसयन्तु सिद्धानि पीतोपदेनहे निजदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं पुष्टिं पिन्दलां वर्णमालिनीं चन्द्रां हिरण्मयशक्तिं जातवेदो महावः आर्द्रां व्याकरणीं वृष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयशक्तिं जातवेदो महावः ताम आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योस्वान् विद्यैरं कुरुदानः यतो भूत्वा जुहुयादाद्यमन्वः सुप्तां पञ्चदशचन्द्र श्रीकामः सततं जपेत् ॐ पद्मासने पद्मपुरो पद्मावने पद्मसम्भवे तन्मे वचस्वामि देव सौख्यं भवाम्याम् अल्पदाये मोदाये धनदाये महाधने धनं मे दुःखां देवी सर्वान् कामां सदेवे पद्मानने पद्मविपद्मपत्रे पद्मप्रिये पद्मदेवताके विश्वप्रिये विश्वमनोपुरे तत्पाद पद्ममयि खण्डितस्व पुत्रपौत्र धनं धान्यं हस्ते स्वादिकवेदतं श्रीमाता आयुष्मन्तं करोतु मे धनमग्निर्धनं वायुः धनं सूर्योदकं वसो धनमिन्द्रो बृहस्पतिर्वरुणं धनमस्मिनौ वैनदेयं सोमं शिवोमं शिवद्रुमसा ओमं धनस्य भूमिनो मह्यं ददातु भूमिना न क्रोधो न मात्सर्यं न लोभो न शुभामतेः देवीकृतपुण्यानां भक्तानां वीरपुत्रं जपे सरस्वतीदेवे सरोजहस्ते कवलतवां सुखगन्धमाल्ये शोभे भगवद्विहरिवल्लभे मनोज्ञे सुखगातुकरीमतीतमह्या त्वं विष्णुपत्नीं क्षमां देवीं माधवीं लक्ष्मीप्रियं देवीं नमाम्यच्युतवल्लभां महालक्ष्मी विद्महे सर्वपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ श्रीर्वज्रस्वामायुष्यमारोग्यमाविद्याशोभानं धान्यं धनं सौभवं सततं दीर्घमायुः ॐ द्यौः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोपदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिब्रह्म शान्तिः सर्वतो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि ओम महालक्ष्मी नमः अभिषेक स्नानं समर्पयामि।